ओम ह्रीं नमः शिवाय च नमः शिवाय। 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 ओम श्री शंकर भगवत पूज्य पाद विरचित सौंदर्य लहरी। ओम ह्रीं शिव शक्त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथं कृतपुण्यः प्रभवति। तनीयां सम्पान्तुं तव चरणपङ्केरुहभवम् विरिञ्चे सञ्चिन्वन् विरचयति लोकान् विकलम् बहत्तेनं सौरी कथमपि सहस्रेण शिरसा हरसंक्षुद्यैनं भजति भसितोद्धूलनविधिम् अविद्यानामन्ततिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तव जडानां चैतन्यस्तवकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवरास्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरेस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः
प्रभवति मोहाय महताम् धनु पौष्पं मोर्वी मधुकरमयी पंचविशिखा वसन्तसामन्तो मलय मरुदायो धनरथ तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलवकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं श्रेणीमपि दधाना करतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरभिटपिबाटी परिव्रते मणिद्वीपे नीपोपवनवति चिन्तामणिग्रहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वां धन्या कतिचन चिदानन्दलहरी महिमूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारा सारैश्चरणयुगलान्तरविगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसां नायमहसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टबलयम् स्वमात्मानं कृत्वा स्वपिसि कुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः सम्भोत् नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रित्रिवलय त्रिरेखाभिः सार्धं
तब शरण कोण परिणता त्वदीयं सौन्दर्यं तुहिन गिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्या दमरललना यान्ति मनसा तपोभिर्दुष्प्रापा मपि गिरीश सायुज्य पदवी नरं वरसीयांसं नयनभिरसं नरमसुजनम् तवापाङ्गालोके पतति मनुधावन्ति सतसः गलद्वेणीबन्धा कुचकलशविस्रस्तसिचया हठात्रोट्यत्काञ्च्यो निगलितदुकूला युवतया शितौ खट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विखट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योतिष्णाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरीणा फणितया कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां सज्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदन कमलामोदमधुरैः तनोच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वी
मरुणिमनिमग्नं स्मरति यः भवन्त्यस्येत्रस्य धनहरिणशालीननयना भवन्त्यस्येत्रस्य वनहरिणशालीननयना सहोर्वस्यावस्या कति कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससद्य संक्षोभं नयति वनिता इत्यतिलघु त्रलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिपुरम्भामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं समयति शकुन्ताधिप इव ज्वरप्लोष्टान् दृष्ट्या सुखयति सुधा धारशिरया तडिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां खण्णामप्युपरि कमलानां तव कलाम् महापद्माटभ्यां गदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायोज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा ॐ त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो रपरमपि शङ्के घृतमभूत् यदेतत् त्वद्रूपं सकलमरुणाभं त्रिनयनम् कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वसर्वं तदिदमनुगृह्णाति
तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते सस्वन् मुकुलितकरोत्तंसमकुटा विरञ्ची पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गति प्रादक्षिण्य क्रमणमसनाद्याहुतिविधि प्रणामसंवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु जनमे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमखाद्याः दिविखदः करालं यत्स्वेलं कवलितवतः कालकलना न सम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहरिपुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रे श्वेतेषु रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिरभिजयते स्वदेहोद्भूताभिर्घ्रणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि
प्रसव परतन्त्रैः पशुपति पुनस्त्वन्निर्बन्धा दखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवतीतरदिदम् शिवशक्तिकामः क्षितिरतरविसितकिरणः स्मरो हंस सक्रस्तदनु च परामारहरयः अमीह्रल्लेखाभिः तिसृभिरवसाने सुघटिता भजन्ते वर्णास्ते तब जननि नाम वयवता स्मरं योनिं लक्ष्मीं कृतयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरविघ्रतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नमात्मानमनघम् अतस्येषस्येषीत्यय मुभय साधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभ्रसे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवी मपि शिवसमानव्यवसितां ययोकान्त्या यान्त्या शशिकिरणसारूप्यशरणे विधूतान्तर्धान्ता विलसति चकोरीव जगति समुन्मीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं तद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टा दशगुणितविद्या परिणति यदा दत्ते दोषा दगुणमखिलमध्यपय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महती क्रोधकलिते दयाद्राया दृष्टि शिशिरमुपचारं रचयति तडित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्ना भरणपरिणाद्धेन्द्रधनुषम् अवश्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सह समयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्या मुदय विधिमुद्दिश्य दयया सनाथाभ्यां यज्ञे जनक जननी मज्जगदिदम्
गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूरणसबलं चन्द्रसकलं धनुस्तौ नासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्कन्धश्लक्षणं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथन बाटी विटपिनाम् तनोतु क्षेमं नस्तव बदन सौन्दर्यलहरी परिवाह स्रोत सरणिरिव सीमन्तसरणि वहन्ति सिन्दूरं प्रबलक बरीभारतिमिर दुषां दन्दैर्वन्दीकृतमिव नवीनार्ककिरणम् करालै स्वाभाव्या दलिकलभसस्त्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं धरस्मेरे यस्मिन् दशन रुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलीयः ललाटं लावण्यद्युतिविमल मा भाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासा दुभजमपि सम्भूय च मिथः सुधालेपस्यूति परिणमतिराकाहिमकरः ध्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सभ्येतरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्तु ते सभ्यं तव नयनमर्कात्मकतया प्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचि समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयै कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नामे व्यवहरण योग्या विजयते कवीनां सन्दर्भस्तव कमकरन्दैक रसिकं कटाक्ष व्याक्षेपे भ्रमरकलभौ करणयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसा स्वादतरलौ असूया संसर्गा दलिकनयनं किञ्चिदरुणम्।